श्रीमत्कर्णाटदिव्यरत्नः सिंहासनस्थितः पट्टाग्रमहीषे कावेरि कपिला मध्यस्थ अष्टदल पद्मकर्णिका शृङ्ग महाफलाचलस्थिते अलिकुल महाकुलाकुल संकुल यदुकुल वंशाब्धि चन्द्रिके यदुराय कृष्णराय राद्यदुवीर युगाध्यक्ष वीर सेव्यमान दिव्य पदाम्बुजे श्रीपीठ महापीठ चम्पकावरणस्थित क्रौञ्चपीठ विराजमान देवदेवते दिव्यचामराज मुनिभूषित अग्निकेशालङ्कृत रुण्डमाला नक्षत्र मालिका शोभित सुरतारनायिके श्रीमज्जगदम्बिके।